ॐ श्रीगणेशाय नमः। हरिः ॐ मा गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहम जानि गर्भधमा त्वम जासि गर्भधम्म। गायत्रे त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्स्नेहा काकुप्सोचिभिः रम्यन्त त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजा षट्पदाः विछन्दाजाश्च सछन्दाः शोचिभिः शम्यन्त त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरेरत्यो न रश्मिन्न जजाग्रतो दूरमुदैति दैवन्ततु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो जज्ञे कृण्वन्ति विदधे खुदीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। जत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजो मुखि जस्मिन् प्रतिष्ठिता रथनाभाविवाराः जस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरश्वानिव जन्मनुख्याने नीयते भीषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं जद्भूतं जच्च भाव्यम् उतामे तत्त्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादश्यामृतं देवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येह भवत् पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः तस्माद्ज्ञात् सर्वहुतः संभृतं पृखदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च जे तस्माद्ज्ञात् सर्वहुतरिचः सामानि जग्निरे छन्दागुंषि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो ह जग्निरे तस्मात् जाता अजावयः तं यज्ञं वरेः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां पुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोका अकल्पयन् जदपुरुषेण विखाजेवा जग्न्यमतन्वत। वसन्तोऽस्यासीदाजङ्ग्रेखम इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः देवाजन्यज्ञन्तन्वाना अवध्नन् पुरुखं पशुम् जदनेन जदनयमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सजन्त जद्रपूर्वे साध्याः सन्ति देवाः। अद्भ्यः संहृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्न यस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्यातम् इष्णन्निखाणामम् इखाण सर्वलोकम् इखाण। हरि ॐ। आशुः शिशानो मृगभो न भीमो घनाघनः क्षोभणश्च रेखणीनाम् सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिखेण जिष्णुना जुतकारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वम् जुतो नर इखुहस्तेन वृष्णा स इखुहस्तैः स निखङ्गिभिर्वशी सगुंसृष्टा स युध इन्द्रो गणेन सगुंसिष्ठजित्सोमपा बाहुसर्द्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोः मित्रा अपबाधमानः प्रभञ्जन् सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यवितारथानाम् बलविज्ञाय स्थविरः प्रवीरः सहस्वान्वाजी समान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमगुं स जाता अनुवीरध्वमिन्द्रगुं सखायो अनुषगुं रवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रीतनाखाडयुध्योष्माकगुंसेन अवत प्रयुत्सु इन्द्र आसान्येता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुशर्ध उग्रम् मुदस्तात् महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्तात् उद्धरेखयमघवन्नायुधानुत्सत्त्वनामामकानामनागुंषि उद्धृत्रहन्वाजिनां वाजिनानुग्रथानां जयता जन्तु घोघाः अस्माकमिन्द्रः समृते खुद्वजे कुस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्माकु देवा अवताहवेगु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दहृत्सु शोकैरन्धेनामित्रास्तमसा सचन्ताम्। अवशिष्टा परापदशरप्ये ब्रह्म सगुंशिते गच्छामित्रान् प्रपद्यश्व मामीखां कञ्चनोचिखः त्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृख्या जथा सथ असौ जासेना मरुतः परेखामभ्येति न ओजसा स्पर्धमान ताङ्गो हत तमसा पव्रतेन जधामि अन्यो अन्यन्न जानन्न चतुर्बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाहा शर्म गच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्बलीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधज्ञपतावविहृतम् वातजूतो जो अभिरक्षत्मना प्रजाः उपोकपुरुधा विराजति उदत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेना पावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावध्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाते तं पत्नथायम्बेनश्चितरं देवानां तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुस्वर्विदम् प्रतीचीनं वृजनन्दोहसे धुनिमाशुञ्जयन्तमनुयाशु वर्धसे अयं वेनश्चोदयत् पृश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपागो सङ्गमे सूर्यस्य शिशुन्न पिपरामतिभिरिहन्ति चित्रं देवानामुदगादनेकं चक्षुमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आन इडाभिर्विदधे सुषस्ति विश्वानरः सविता देव एतु अपि जथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जगद्यगच्च पित्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वशे तारणे विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्यार्कर्तोर्भिततगुं सञ्जभार जदेदयुक्तः हरितः सधस्तादाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपस्थे अनन्तमन्यदृशदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति बण्मः असि सूर्यबणादित्यमः असि महस्ते सतो महिमा पर्षते देवमः असि भट्सूर्यस्रवसामः असि सत्रा देवमः असि मह्ना देवानां सूजः पुरोहितो विभज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्या देवा उदिता सूर्यस्य निरगुंहसः विपृता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सवितारथेन देवो जाति भुवनानि पश्यन्। हरिः। ॐ मा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनि तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिकुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि जथानः सर्वमि जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो देव्यो भिखका अयुश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासु वा असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गोरुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुहेण ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहाजः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वान्नो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तु मुनयोरात्म्योर्ज्याम् जाश्च ते हस्त इह महापराता भगवो बप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इखव आभुरस्य निखङ्गदिः जाते हेतिर्मे दुष्टमहते बभूवते धनुः तयास्मान् विश्वस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ज इकोधिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्टगुं सहस्राक्षशते खुदे निशीर्जशल्यानामुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय कृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानोपधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो गोकुमानो अश्वे कुरीरिखः मानो वीरानुद्रभाविनो बधीरेह विखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः षट्पिञ्जराय त्विहीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो कमलुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये पारिवस्कृताय पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोकाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय सेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघाघुसद्भ्यो मुषणतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुरुञ्जानां पतये। नमो नम इकुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्योषद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्योऽश्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च क्षितिकण्ठाय च नमः कपर्दिने च वियुतकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मे दुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परकीयसे च नमो वृद्धाय च समृद्धे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शिभ्याय च नम ऊर्म्याय चावसुन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च पुण्याय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नम उर्पजाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नम आशुखेणाय चाशुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च सरस्याय च नमो नागेयाय च वैशन्ताय च नमः कोप्याय चावट्याय च नमो बीद्र्याय चातप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ध्याय चावर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थाय। कुलाय च कुल्याय च नमः। सत्याय च फेन्याय च नमः। श्रीगत्याय च प्रवाज्याय च नमः। किपुंशिलाय च क्षयणाय च नमः। कपर्दिने च पुरस्नये च नमः। हिरण्याय च प्रपत्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय च निवेक्त्याय च नमः। काट्याय च गह्वरेष्ठाय च नमः। सुख्याय च हरित्याय च नमः। पागुसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्याय च नमः। पर्णाय च पर्णसदाय च नम उद्गुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वकेभ्यो नमो भिक्षिणकेभ्यो नम आनिर्हतेभ्यः। नापे अन्नसस्पते दारिद्र्यनीललोहित आसां प्रजानां मेखां पशूनां माभिर्मारोमोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः। यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्र शिवा तनूः शिवा विश्वाः भेखजी शिवा ऋतस्य भेखजीतया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेखस्य दुर्मतिरघायोः अवस्थिरामघवध्नस्तनुकमी ध्वष्टोकायतनयाय मृड मीदुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विकिर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् एकागुसहस्रयोजनेव धन्वानि तन्वसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भव अधिदेकागुसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपस्थिताः एकागुसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः एकागुसहस्रयोजनेव धन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः एकागुसहस्रयोजनेव धन्वानि तन्मसि ये पदापतिरक्षय ऐलवृदा आयुर्जुधः तेकागुसहस्रयोजनेव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रिकास्तानि खङ्गिरणः एकागुसहस्रयोजनेव धन्वानि तन्मसि जेने खुपि पात्रे खुपिबतो जनान्न एकागुसहस्रयोजनेव धन्वानि तन्मसि ज एतावन्तश्च भूयागुसश्च दिशो रुद्राभितस्तिरे एकागुसहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिविजेकाम्बरिखमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे धर्मः नमोऽस्तु रुद्रेभ्यो चेन्तरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः। ॐ स्वाहा ॐ भुवः ॐ भूः। हरिः ॐ वयगुं सोमव्रते तव मनस्तनूः बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्बिकया तञ्जुखस्वाहैकते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमजवदेवन्त्र्यम्बकम् जधानोपस्य संस्करद्यथानः श्रेयसस्करद्यथानोऽभ्यवसाय यात भेखजमसि भेखजङ्गमेश्वाय पुरुषाय भेखजम् सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतीः अवततधन्वापि नागावसः कृत्तिवासा अयिगुंसन्नः शिवोतीः त्र्यायुखञ्जमदग्नेः कश्यपस्य त्र्यायुखम् यद्देवे कुत्र्यायुखं तन्नो अस्तु त्र्यायुखम् शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखेनाद्याय प्रजननाय याय स्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च सासंवाश्चाभियुवाच पिक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृष्ण हृदयेन भवञ्चक्न सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परेशव्येनो ग्रन्थेवं वरिष्ठुना वसिष्ठहनुः शृङ्गेनिकोशाभ्याम् उग्रल्लोहितेन मित्रगुं सौभृत्येन रुद्रं दोर्भृत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान्वमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पास्यं महादेवस्य जकिक्षपस्य वनिष्ठो पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा बियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा। हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक् मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोगुखि च मे शरीरं। शरीराणि च म आयुश्च मे जरा च मे जदनेन कल्पन्तां ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे भरिमा च मे प्रथिमा च मे बर्हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जदनेन कल्पन्तां सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाणं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्पन्तां ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जदनेन कल्पन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसूश्च मे सीरं च मे लयश्च मे जदनेन कल्पन्तां शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जश्च मे जदनेन कल्पन्तां ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृखिश्च मे वृष्टिश्च मे चैत्रं च म औद्भिद्यं च मे जदनेन कल्पन्तां रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षुच्च मे जदनेन कल्पन्तां विद्यं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्तां व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जदनेन कल्पन्ताम् अग्निश्च मे आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे रथश्च म एमश्च म इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपागुंसुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्रश्च मे महावैश्वदेवश्च मे मरुत्वतीया। सत्याश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जग्नेन कल्पन्तां रुचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणी च मे पूतभिश्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे ववृथश्च मे स्वगाकारश्च मे जग्नेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः शक्वरयो दिशश्च मे जग्नेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे पूर्वष्टीवे बृहद्रथन्तरे च मे जग्नेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जग्नेन कल्पन्ताम् चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जग्नेन कल्पन्ताम् त्र्यविश्च मे त्र्यवी च मे द्वितीयवाट् च मे द्वितीयो हि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट् च मे तुर्जौ हि च मे जग्नेन कल्पन्ताम् पष्ठवाट् च मे पष्ठौ हि च म उक्षा च मे वशा च मरिखवश्च मे मेहश्च मे नड्वांश्च मे धेनुश्च मे जग्नेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा पतये स्वाहा नेमुग्धाय स्वाहा मुग्धाय वैनगुंशिन य स्वाहा विनगुंशिन आन्त्याय नाय स्वाहान्त्याय नाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते मित्राय जनतासि जमन ऊर्जित्वा वृष्टित्वा प्रजानान्त्वाधिपत्याय आयुर्जत्नेन कल्पतां प्राणो जत्नेन कल्पतां चक्षुर्जत्नेन कल्पतां श्रोत्रं जत्नेन कल्पतां वाग्जत्नेन कल्पतां मनो जत्नेन कल्पतामात्मा जत्नेन कल्पतां ब्रह्मा जत्नेन कल्पतां ज्योतिर्जत्नेन कल्पतां गुस्वर्जत्नेन कल्पतां पिष्टं जत्नेन कल्पतां जज्ञो जत्नेन कल्पतां सोमश्च जजुश्च निक्च साम च बृहच्च रथन्तरं च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमविट् स्वाहा। हरिः ॐ मारिचं वाचं प्रपद्ये मनो जजुः प्रपद्ये सामं प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुः हृदयस्य मनसो भाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य यष्पतिः। भूर्भुवः स्वः कयानश्चित्र आभुवदूते सदा वृधः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामग्गो हिष्ठो मत्सदन्धसः दृढाचिदारुजे बसु अभिखुणः सखीनामविता चरित्रेणाम सतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृहन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुष्पदे शन्नो मित्रः शं वरुणः शन्नो भवतर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुशन्नस्तपतु सूर्यः शन्नः कणिकदद्देवः पर्जन्यो अभिवरेखतु आहानिशं भवन्तु नः शग्गो रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणारातहव्य शन्न इन्द्रापोखणा वाजसातौ शमिन्द्रा सोमा सुहिताय सञ्जोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये सञ्जोरभिस्रवन्तु नः स्योना पृथिविनो भवानिक्षरा निवेशनि गच्छानः शर्म सप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्य वाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुं हमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुं हमाजोक्ते सन्दृशि जीव्या सञ्जोक्ते सन्दृशि जीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्तुर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो न अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सौमित्रियान् आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजञ्च भयं दिक्मः तच्चक्षुर्देव हितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोश्चत्रे स्थो विष्णोः स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा। देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम। शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः। निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्जाय विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रन्तन्न आसुव। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे काम वा एकवेदानागुरसो यत्साम सर्वे कामे वैनमेतद्वेदानागुरसेनाभिकिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। हर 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 महादेव।